श्री गणेशाय नमः। अथ श्री वटसावित्री स्तोत्र। ध्यानं शुद्धस्फटिकसङ्कासां सावित्रीरुचिराननां पद्मासनां राजपुत्रीं वीणापुस्तकधारिणीं त्रैलोक्यसुन्दरीं ध्यायेत् दिव्याभरणभूषितां नवयौवनभूषाढ्यां पक्वबिम्बाधरां शुभाम्। ॐ सावित्रीदेव्यै नमः। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहं। सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं शची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्व कृतं जन्मशतैरपि भस्मीभवतु तत्सर्वम् अवैधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। श्रीवटसावित्री देव्यार्पणमस्तु। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहं। सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं शची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्व कृतं जन्मशतैरपि भस्मीभवतु तत्सर्वम्। अवैधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। श्रीवटसावित्री देव्यार्पणमस्तु। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहं। सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं शची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धर वरानने। यन्मया दुष्कृतं सर्व कृतं जन्मशतैरपि भस्मीभवतु तत्सर्वम् अवैधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। श्रीवटसावित्री देव्यार्पणमस्तु। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहं। सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं शची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धर वरानने। यन्मया दुष्कृतं सर्व कृतं जन्मशतैरपि भस्मीभवतु तत्सर्वम् अवैधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। श्रीवटसावित्री देव्यार्पणमस्तु। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया। आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहं। सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं शची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्व कृतं जन्मशतैरपि भस्मीभवतु तत्सर्वम् अवैधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। श्रीवटसावित्री देव्यार्पणमस्तु। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया। आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहं। सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं शची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने। त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्व कृतं जन्मशतैरपि भस्मीभवतु तत्सर्वम् अवैधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। श्रीवटसावित्री देव्यार्पणमस्तु। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया। आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधरं देवं महिषारूढमेव च। चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहं। सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं शची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्व कृतं जन्मशतैरपि भस्मीभवतु तत्सर्वम् अवैधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। श्रीवटसावित्री देव्यार्पणमस्तु। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया। आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधरं देवं महिषारूढमेव च। चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहं। सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं शची लक्ष्मीस्त्वं त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्व कृतं जन्मशतैरपि भस्मीभवतु तत्सर्वम् अवैधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। श्रीवटसावित्री देव्यार्पणमस्तु। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया। आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहं सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी। तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं शची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्व कृतं जन्मशतैरपि भस्मीभवतु तत्सर्वम् अवैधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। श्रीवटसावित्री देव्यार्पणमस्तु। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया। आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहं सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी। तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं शची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्व कृतं जन्मशतैरपि भस्मीभवतु तत्सर्वम् अवैधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। श्रीवटसावित्री देव्यार्पणमस्तु। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया। आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहं। सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं शची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्व कृतं जन्मशतैरपि भस्मीभवतु तत्सर्वम् अवैधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। श्रीवटसावित्री देव्यार्पणमस्तु।